श्रीगुरुभ्यो नमः। भूषणसारः स्फोटनिर्णयः। जातबोधस्थले अजनितान्वयबोधत्वरूपस्य तात्पर्यविषयान्वयबोधानुपहितत्वस्य अभावेन उक्तदोष अनवकाशात्। जातबोधस्थले बोधः जातः तर्हि अजनित अन्वयबोधत्वरूपस्य तात्पर्यविषयान्वयबोध अनुपहितत्वस्य इदानीं किमुक्तं तात्पर्यविषयान्वयबोध अनुपहितत्वे सति बोधः भवति। तात्पर्यविषयान्वयबोध अनुपहितत्वे असति बोधः न भवति। நம்ம இந்த சப்தம் அதாவது ஒரு சப்தமானது ஒரு அர்த்த விஷயகமான ஞானத்தை உண்டு பண்ணிடுத்து அப்படின்னு சொன்னால் அந்த சப்தம் எப்படிப்பட்ட சப்தம் அப்படின்னா தாத்பர்ய விஷயான்வயபோத அனுபகித உபஹிதா சப்தான்னு சொல்லணும், அல்லது அனுபகிதத்துவ அபாவவான் அப்படின்னு சொல்லணும். புரிஞ்சுதா? அந்த தாத்பர்ய விஷயான்வய போத அனுபகிதத்துவம் இருக்காது. என்னதுன்னார் அஜனிதான்வய போதத்துவம்னு. அது அஜனித அன்வய போதத்துவம். யஸ்மின் சப்தே अन्वयबोधः येन शब्देन अन्वयबोधः न जनितः सः शब्दः अजनित अन्वयबोधत्ववान्. प्रथमक्षणे घटमानय इति उच्यते. प्रथमक्षणे घटमानय इति यः शब्दः तेन शब्देन अन्वयबोधः न जनितः. एवञ्च प्रथमक्षणे यः शब्दः सः अजनित अन्वयबोधत्ववान् विद्यते. तादृशशब्देन द्वितीयक्षणे ज्ञानं भवति. द्वितीयक्षणे ज्ञानं जातं. तृतीयक्षणे अपि प्रथमक्षणे उच्चारितात् शब्दात् ज्ञानं भवतु नाम इति प्रश्नः. तदानीं वदति किं कारणम् इत्युक्ते प्रयुक्तः शब्दः कारणम् इति त्वया उक्तं. सति कारणे कार्यं स्यात्. तृतीयेऽपि क्षणे कारणं विद्यते इति कारणात् तृतीये अपि क्षणे कार्यस्य उत्पत्तिः स्यात्. कार्यं नाम अर्थबोधः इति, शाब्दबोधः इति. तद् जायतां नाम इति प्रश्नः. तदानीं तृतीयक्षणापेक्षया प्रथमक्षणोत्पन्नशब्दं यदि पश्यामः तर्हि सः शब्दः द्वितीयक्षणजनित शाब्दबोधनिरूपित जनितान्वयबोधत्वविशिष्टः न तु अजनितान्वयबोधत्वविशिष्टः. एवञ्च अजनितान्वयबोधत्व अभाववान् विद्यते. तदेव शब्दान्तरेण यदि वक्तव्यं तात्पर्यविषयान्वयबोध अनुपहितत्वं नास्ति, तात्पर्यविषयान्वय अनुपहितत्व अभाववत्वं विद्यते इति कारणात् कारणे सत्यपि सति प्रतिबन्धके यथा वा कार्योत्पत्तिः न स्यात् तद्वत् सत्यपि कारणे एतादृशस्य प्रतिबन्धस्य सत्वात् कार्यं शाब्दबोधरूपं कार्यं तृतीयक्षणे न भवति. एवं वक्तुं शक्यते प्रतिबन्धः इति मया उक्तम् अथवा सः मास्तु. कारणदले एतदुभयं विद्यते. न केवलं प्रयुक्तत्वम् अपि तु तात्पर्यविषय अन्वयबोध अनुपहितत्वावच्छिन्न
प्रयुक्तत्वं स्यात् शब्दस्य एवञ्च विशेषणदलं नास्ति इति कृत्वा तत् कारणमेव नास्ति इति वक्तव्यं तद् उचितमिति चिन्तये तत्र प्रतिपादनार्थं प्रतिबन्धः इति उक्तवान् तन्मास्तु यदि तु अनेन वाक्येन शाब्दबोधद्वयं जायताम् इति तात्पर्यं तदा तत्र बोधद्वयस्य तात्पर्यविषयतया प्रथमशाब्दबोधे जातेपि स्वरूपतः शब्दनिष्ठस्य बोधद्वयानुपहितत्वस्य सत्वात् पुनरपि शाब्दबोधो जायते एव तात्पर्यविषयबोध समानाकारबोध अनुपहितत्वस्यैव शाब्दबोधजनकशब्दे प्रविष्टत्वात् उपरि किमर्थम् अलङ्कारशास्त्रादिषु एवं व्यवहारः भवति। इदानीं श्वेतो धावति इति प्रयुङ्क्ते श्वेतो धावति इति प्रथमक्षणे प्रयुक्तं प्रथमक्षणे सः शब्दः कथमस्ति तस्मिन् शब्दे किमस्ति इति पृष्टे तात्पर्यविषय अन्वयबोध अनुपहितत्वं विद्यते तस्मिन् शब्दे एवञ्च प्रथमक्षणे यः शब्दः सः द्वितीयक्षणे शाब्दबोधं जनयति। द्वितीयक्षणे कीदृशः शाब्दबोधः जातः श्वेतवर्णः कश्चन धावति श्वेतः धावति इति बोधः जातः। सः वदति श्वेतवर्णः धावति इत्येव किल त्वया प्रयुक्तस्य वाक्यस्य अर्थः इति पृच्छति परन्तु प्रयोक्ता तावत् हसति मन्दहासं करोति। एवं च न केवलम् अयम् अर्थः अपि तु अन्योपि अर्थः विद्यते इति मन्दहासेन ज्ञापयति। तर्हि तृतीयक्षणे तस्य श्रोतुः अन्यः बोधः जातः श्वा इतः धावति। इदानीं पश्यतु त्वया किम् उक्तं यस्मिन् शब्दे तात्पर्यविषय अन्वयबोध अनुपहितत्वं विद्यते स एव शब्दः शाब्दबोधं जनयति इति। प्रथमक्षणे श्वेतो धावति इति शब्दे तात्पर्यविषय अन्वयबोध अनुपहितत्वं विद्यते इति कारणात् द्वितीयक्षणे तस्मात् प्रयुक्तात् शब्दात् श्वेतवर्णः कश्चन धावति इति शाब्दबोधः जातः अङ्गीकरोमि। परन्तु तृतीयक्षणे तस्य बोधः जातः किल श्वा इतः धावति इति सोऽपि शाब्दबोधः कस्मात् जातः इति पृष्टे श्वेतो धावति इति वाक्यादेव। परन्तु तृतीयक्षणापेक्षया प्रथमक्षणे विद्यमानः शब्दः कीदृशः अस्ति इति पृष्टे तात्पर्यविषय अन्वयबोध अनुपहितत्व विशिष्टः न अपि तु तात्पर्यविषय अन्वयबोध उपहितत्ववान् अथवा अनुपहितत्व अभाववान् एव। तर्हि सः तृतीयक्षणे श्वा इतः धावति इति शाब्दबोधं न जनयेत् अपि लोके जनयति। एवं रीत्या यदि तृतीयोपि अर्थः इष्टः चतुर्थोपि अष्टः पञ्चमोपि अष्टः काव्यादिषु एकमेव वाक्यं भवति परन्तु प्रथमक्षणे एकस्य अर्थस्य स्फूर्तिः द्वितीयक्षणे एकस्य अर्थस्य तृतीयक्षणे चतुर्थक्षणे एवञ्च बहवः अर्थाः क्रमशः भवेयुः। तदानीं ध्वनिः इति तदर्थं कः व्यापारः इति बहु विचारः चलति। त्वया एतत् लक्षणं तावत् किम् अव्याप्तं किल एवञ्च तत्र बोधः न भवति इति न वक्तुं शक्यते। यतः बोधस्तु भवति लोकव्यवहारे भवति। एवञ्च एतत् लक्षणम् इष्टस्थले न अन्वितम् इति कारणात् लक्षणं किम् अव्याप्तं भवति। किं कर्तव्यम् इति पृच्छति। तदानीं वदति न यः श्वेतो धावति इति वाक्यं प्रयुङ्क्ते तस्य तात्पर्यं कुत्र इत्युक्ते उभयोः अपि अर्थयोः तात्पर्यं विद्यते। तस्य मनसि किं विद्यते अयं शब्दः कः शब्दः श्वेतो धावति इति अयं शब्दः श्वेतवर्णः धावति इति एतादृश अर्थमपि बोधयतु श्वा इतः धावति इति तादृशमपि अर्थं बोधयतु इति तादृश इच्छा विद्यते। तर्हि
श्वेतो धावति इति वाक्यप्रयोक्तृदृष्ट्या श्वेतो धावति इति वाक्यस्य तात्पर्यविषयः कः इत्युक्ते द्वावपि तात्पर्यविषयौ प्रथमोपि अर्थः तात्पर्यविषयः अर्थः तात्पर्यः सः परः यस्य सः तत्परः तत्परस्य भावः तात्पर्यं सः इत्युक्ते यः वक्ता विद्यते शब्दप्रयोक्ता विद्यते तस्य मनसि कश्चन अर्थः विद्यते स एव अर्थः परः मुख्यः सः परः यस्य इत्युक्ते यस्य शब्दस्य कस्य शब्दस्य श्वेतो धावति इति शब्दस्य परः शब्दः मुख्यः शब्दः मुख्यः अर्थः सः इत्युक्ते अर्थः परः मुख्यः यस्य इत्युक्ते यस्य शब्दस्य मुख्यः अर्थः कश्चन इष्टः विद्यते सः शब्दः तत्परः इत्युच्यते तात्पर्यं कुत्र भवति तत्परे शब्दे भवति प्रयुक्ते शब्दे तात्पर्यं भवति अवगतं वा एवञ्च अयं शब्दः लोके अपि विद्यते कश्चन शब्दं प्रयुङ्क्ते कश्चन अर्थः बुध्यते अन्येन सः कुप्यति किमर्थम् एवम् उक्तवान् इति நான் அப்படி நினச்சி இன்னும் சொல்லடா இப்படி நினச்சி சொன்னான்னா இந்த அர்த்தத்தில் சொன்னேன்றான் अस्मिन् अर्थे मया प्रयुक्तं तर्हि प्रयोक्तुः मनसि अस्य वाक्यस्य अयम् अर्थः प्रधानः भवतु यद्यपि अस्य वाक्यस्य अनेके अर्थाः भवितुम् अर्हन्ति तथापि अस्य वाक्यस्य अयमर्थः प्रधानः भवतु इति तमर्थम् इत्युक्ते अर्थविशेषं मनसि निधाय एव अमुं शब्दं प्रयुङ्क्ते तर्हि अयं शब्दः तत्परः अस्मिन् शब्दे तात्पर्यं विद्यते एवञ्च तात्पर्यस्य विषयः कश्चन अर्थः विद्यते किल स एव तात्पर्यविषय अन्वय बोध उपहितत्वं यदि अन्वयबोधः जातः तर्हि तादृश अन्वयबोधेन उपहितः भवति अयं शब्दः तादृश जातः अन्वयबोधः एव उपाधिः तादृशेन जातेन अन्वयबोधेन उपाधिना विशिष्टः शब्दः उपहितः इत्युच्यते एवञ्च द्वितीयक्षणे तात्पर्येति किमर्थं प्रयुक्तम् इत्युक्ते मया एकः शब्दः प्रयुज्यते द्वितीयक्षणे श्रोता तावत् अन्यं यं कमपि अर्थं मनसि निधाय कुप्यति इत्युक्ते तर्हि तदानीम् अयं शब्दः तात्पर्यविषय अन्वयबोध अनुपहितः एव ननु द्वितीयक्षणे मया अन्यः अर्थः स्वीकृतः अन्यः अर्थः स्वीक्रियतां नाम परन्तु तदर्थप्रतया मया अयं शब्दः न प्रयुक्तः एवम् अवगतं वा एवञ्च द्वितीयक्षणे न तात्पर्य अविषयीभूत अन्वयबोधे जाते अपि सः प्रथमक्षणोत्पन्नः शब्दः तात्पर्यविषय अन्वयबोध अनुपितः एव भवति एवञ्च अयं वदति सान्त्वयति मया सः अर्थः न प्रयुक्तः तस्मिन् अर्थे न प्रयुक्तः ओ एवं वा ओ तर्हि अयमर्थः वा इति वदति तर्हि द्वितीयक्षणे कश्चन बोधः जातः तथापि सः तात्पर्यविषयः नास्ति इति कृत्वा तदानीमपि प्रथमक्षणोत्पन्नशब्दे किं विद्यते तात्पर्यविषय अन्वयबोध अनुपहितत्वं विद्यते इति कारणात् तृतीयक्षणे अभिप्रेतस्य अर्थस्य बोधः भवति अभिप्रेतार्थविषयकबोधः भवति सामान्यव्यवहारः संस्कृतव्यवहारः अन्यथा भवति शास्त्रव्यवहारம்னா கடாமுடான்னு இருக்கும் சாமானிய விவகாரத்தில் நமக்கு புரிஞ்சிடும் சாஸ்திரம் வரும்போது கொஞ்சம் ஆனால் அவனுக்கு சாஸ்திரம் பழக்கமாயிட்டுனா அதுதான் கரெக்டுன்னு தோணும் இது ஒன்றும் கிளாரிட்டி இல்லையே லோக விவகாரம் கிளாரிட்டியே இல்லையேன்னு தோணும் ओके इदानीं वदति भवति एतत् प्रसङ्गात् उक्तमया तत् त्यज्यतां काव्येषु श्वेतो धावति इत्यत्र तृतीयक्षणे तावत्
श्वायितः धावति इति बोधः तावत् नैव स्यात्। त्वदुक्तरीत्या तात्पर्य विषय अन्वयबोध अनुपहितत्वे सत्येव अनुपहितत्वावच्छिन्नः एव शब्दः बोधजनकः इत्युक्ते शब्दबोधजनकः इत्युक्ते तृतीयक्षणे श्वायितः धावति इति बोधः न स्यात्। तत्र वदति न तत्र तात्पर्य इति उक्तत्वात् यः प्रयोक्ता तस्य अर्थद्वयमपि तात्पर्यविषयः एव। एवञ्च द्वितीयक्षणे यद्यपि श्वेतवर्णः धावति इति एकः बोधः जायते तथापि अन्यः अर्थः कः अर्थः श्वायितः धावति इति तादृशम् अर्थमादाय यदि पश्यामः तर्हि तत्र द्वितीयक्षणे तत्र शब्दः कथं विद्यते तात्पर्य विषय बोध अनुपहितत्वावच्छिन्नः एव विद्यते इति कारणात् सः तृतीयक्षणे बोधं जनयेत्। एवं रीत्या शतम् अपि अर्थाः भवन्तु नाम ते सर्वेपि अर्थाः तात्पर्यविषयाः। एवञ्च अवगतं वा क्लेशः नास्ति इति वदति। यदि तु अनेन वाक्येन शाब्दबोधद्वयं जायताम् इति तात्पर्यं तदा तत्र बोधद्वयस्य तात्पर्यविषयतया प्रथमशाब्दबोधे जातेपि स्वरूपतः शब्दनिष्ठस्य बोधद्वय अनुपहितत्वस्य सत्वात् एवञ्च बोधद्वयानुपहितत्वमेव इष्टं तत्र तत्तावत् नास्ति। यदि शतं बोधाः तर्हि तत्र सत्यं एवं कश्चन उपायः उक्तः तार्किकैः न परन्तु सः किं वदति अन्यथा वदति रसगङ्गा कुवलयानन्दे वा चित्रमीमांसायां दीक्षितः वदति शब्दः तावत् एकम् अर्थं बोधयित्वा सः तत्र उपरमेत् इति निर्बन्धः नास्ति। तत्र अनेकान् अर्थान् बोधयितुं यदि सः शब्दः समर्थः तर्हि सर्वान् अपि अर्थान् सः बोधयेदेव, उपशान्तः न भवति। बाणः विद्यते, कस्यचित् बाणस्य तावत् वेगः स्वल्पः विद्यते, एकमेव वटवृक्षं सः भेदयति। अन्यः रामेण प्रयुक्तः बाणः 7 सालवृक्षान् तत्र भित्त्वा ततः पुरतः गच्छति इति वर्णयति। तर्हि एकः वृक्षः मया तावत् भिन्नः पर्याप्तम्, अहं तावत् ग्रामं गच्छामि इति तावत् शब्दस्य यदि शक्तिः विद्यते तर्हि करोतु नाम इति वदति। एवञ्च एकया एव शक्त्या किमर्थं सः वदति इत्युक्ते द्वितीय अर्थबोधनाय लक्षणा आवश्यकी, व्यञ्जना आवश्यकी इति मास्तु शक्त्या एव सर्वस्यापि अर्थस्य बोधः भवतु इति कञ्चन उपायं वदति। एते तावत् अन्यथा वदन्ति, प्रायः स एव विषयः परन्तु अन्यथा वदन्ति। किमर्थं लक्षणं तथा अङ्गीकृतमिति कृत्वा लक्षणपरिष्कारार्थम् एतद् उच्यते। बोधद्वयानुपहितत्वस्य सत्वात् पुनरपि शब्दबोधो जायते एव। तात्पर्यविषयबोध समानाकारबोध अनुपहितत्वस्यैव शाब्दबोधजनकशब्दे प्रविष्टत्वात्। शाब्दबोधजनकशब्दे, शाब्दबोधजनकः शब्दः कुत्र विद्यते? प्रथमक्षणे विद्यते। तत्र किं विद्यते? तात्पर्यविषयबोध समानाकारबोध अनुपहितत्वं। यद्यपि सामान्यतया द्वितीयक्षणोत्पन्न शाब्दबोधानुरोधेन तात्पर्यविषयबोध अनुपहितत्व अभावः एव विद्यते। तथापि अभीष्टः अर्थः कः इत्युक्ते अर्थद्वयविषयकः शब्दबोधः। तात्पर्यविषयबोध समानाकारबोध। इदानीं तावत् कः बोधः? एकार्थविषयकः बोधः। मया तावत् अभिप्रेतः द्व्यर्थकविषयः सः तावत्। एवञ्च यदि वक्त्रा अर्थद्वयम् अभिप्रेतं तर्हि द्वितीयार्थस्य शाब्दबोधे भाणानन्तरमेव सः शब्दः तात्पर्यविषय अन्वयबोध उपहितः भवति इति तात्पर्यं।
जनक ननु एवमपि वाक्यसमुदायरूपमहावाक्यतः बोधानुपपत्तिः तात्पर्यविषयबोधसमानाकारबोधोऽभितत्वस्यैव सत्त्वादिति चेन्न बोधे समानाकारकत्वस्य अन्यून अनतिरिक्तविषयकत्वस्वरूपस्य विवक्षितत्वेन महावाक्यजन्यबोधस्य च अधिकविषयकतया तज्जन्यबोधे बाधकाभावात् तथा च इति खण्डवाक्यं महावाक्यम् इति विद्यते। खण्डवाक्यात् एकः बोधः इदानीमेव उक्तं किं घटम् इत्युक्ते तत् खण्डवाक्यं। घटम् इत्यतः एकः शब्दबोधः जातः। तदनन्तरं किं घटम् आनय, घटम् आनय इति पर्यन्तम् एकः शब्दबोधः। घटम् आनय अवगतं वा? पूर्वपङ्क्तौ तावत् शब्दबोधत्रयं प्रदर्शितं। कुत्र? घटमानय इत्यत्र घटमानय इति वाक्यविषये शब्दबोधत्रयं प्रदर्शितं। तर्हि तावत् खण्डवाक्यं विद्यते, तदनन्तरं महावाक्यं विद्यते, एवञ्च महावाक्ये खण्डवाक्यमपि अन्तर्भूतं। तर्हि खण्डवाक्यं कथं स्यात्? तत्र तात्पर्यविषय अन्वयबोध उपहितं स्यात् खण्डवाक्यं। महावाक्यं तावत् अनुपहितं स्यात्। महावाक्यस्य अर्थः तावत् इदानीमेव अस्माभिः दृश्यते। खण्डवाक्यस्य अर्थः पूर्वमेव ज्ञातः। तदानीं बहून् खण्डवाक्यार्थान् आदाय एव एकः महावाक्यार्थः भवति। तर्हि खण्डवाक्यानुरोधेन यदि पश्यामः तात्पर्यविषय अन्वयबोध उपहितत्वं स्यात्। तर्हि तेभ्यः खण्डवाक्येभ्यः महावाक्यार्थबोधः न भवति इति पृच्छति। तदर्थं समाधत्ते अनन्तरं पश्यामः।